गताः, वयं तु सर्वत्र अन्वेषणं कृतवन्तः। अस्माकं प्रतिवेशिगृहे सत्यनारायणपूजा भवति स्म। वयं तत्र गतवन्तः, पूजा समाप्य प्रसादमपि स्वीकृतवन्तः। अस्तु, अत्र अस्ति प्रसादः, भवन्तः अपि स्वीकुर्वन्तु। अस्तु, परन्तु कोऽयं सत्यनारायणः? भवान् न जानाति किं? चिन्ता मास्तु, सत्यनारायणकथाम् अधिकृत्य निर्मितं चलच्चित्रं पश्यामः। अनन्तरं कदाचित् पश्यामः। अनन्तरम् अधुना एव पश्यामः। भक्त्या श्रद्धया कोऽपि जनः इष्टं फलं प्राप्नोति इति चलच्चित्रे निरूपितमस्ति। यथा सर्वे अवगन्तुं शक्नुवन्ति तथा संस्कृतभारत्या संस्कृतेन एतत् चलच्चित्रं निर्मितमस्ति। श्री सत्यनारायणाय नमः। ओम श्री सत्यनारायणाय नमः। अस्ति नैमिषं नाम प्राचीनम् अरण्यम्। तत्र शौनकमुनिः 88 मुनिभिः सह लोककल्याणार्थं तपः करोति स्म। एकदा सूतमुनिः अरण्यम् आगच्छति। अहो तपश्रेष्ठ, नमो नमस्ते। नमो नमः शौनकमुनये, अपि नाम तपोभिर्वर्धते? आं महर्षि, वयं तु लोककल्याणार्थं तपश्चरामः, तथापि मानवानां कष्टानि न न्यूनीकृतानि। तेषां पुरुषार्थसिद्धये उपायः सूच्यतामिति प्रार्थये। भवान् मानवोद्धारणाय निस्वार्थं प्रश्नं कृतवान्। एकदा नारदमुनिः अपि महाविष्णुम् एतं प्रश्नं पृष्टवान्। महाविष्णुना प्रोक्तं समाधानं कथयामि, शृणु तावत्। अहो भाग्यम् अस्माकम्। कृपया सावधानं श्रूयताम्। विविधेषु लोकेषु सञ्चरन् कदाचित् नारदमुनिः भूलोकं प्राप्तवान्। तत्र दुःखम् अनुभवतः जनान् दृष्टवान्। नारायण नारायण, अहो बता, अत्र जनाः दुःखसागरे नितान्तं निमग्नाः। केचन बुभुक्षया पीडिताः, अन्ये विविधैः रोगैः, नैके कामक्रोधादिभिः अन्धाः जाताः। नारायण नारायण, ते खलु पूर्वजन्मनि कृतानां कर्मणां फलम् एव अनुभवन्ति इति जानामि। तथापि तेषां परिस्थितिं दृष्ट्वा कस्य वा हृदयं नादुयेत्। मानवानां साहाय्यं निश्चयेन करणीयं, परन्तु किं करवाणि? तेषां दुःखस्य निवारणं कथं भवेत्? सर्वलोकत्राता महाविष्णुः एव सर्वं जानाति, तमेव पृच्छामि। नारायण नारायण। नारायण नारायण, जगन्नाथाय नमः, वासुदेवाय नमः, दयानिधये नमः। भद्रं ते मुने नारद, बहुकालानन्तरं ननु भवतः वैकुण्ठागमनं। वत्स, कथय, किमर्थम् आगतोऽसि? हे दीनदयालो, सर्वज्ञोऽसि, मम कथनीयं किमस्ति? तथापि याचे, त्वमेव मम आश्रयः खलु। निस्सङ्कोचं पृच्छतु नारद। हे भगवन्, भूलोके मानवाः संसारसागरे विविधानि कष्टानि अनुभवन्ति। कथं सर्वे निरामयाः स्युः? कुतः उपशमनं प्राप्नुयुः? अस्ति कश्चित् सुलभोपाय?
नारद अथ किं मानवदुःखनिवारणाय श्रीसत्यनारायणपूजा खलु सुलभः मार्गः। यथाविधि यदि पूजा क्रियते तर्हि क्षेम स्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्धिः भवति। सर्वः अपि जनः सुखेन जीवति। आहा प्रभो, एवं वा? कथमेषा विविधातव्या, कदा करणीया? कृपया विवृणोतु। नारद, एषा पूजा पौर्णम्यां वा एकादश्यां वा संक्रान्त्यां वा कस्मिंश्चित् शुभे दिने वा यथाविधि करणीया। कृतसङ्कल्पः बन्धुमित्रैः सह पूजयेत्। कदली मधु क्षीर दधि गोधूमचूर्णैः प्रसादं कृत्वा भगवते निवेदयेत्। तत्परं श्रीसत्यनारायणकथां शृणुयात्, श्रावयेत् च। सर्वेभ्यः प्रसादं दद्यात्। श्रीसत्यनारायणस्य पूजनं मानवानाम् इष्टकामसिद्ध्यर्थं भवति। विशिष्टतया कलियुगे एषा पूजा आनन्दं कल्पयति। धन्योऽस्मि धन्योऽस्मि। ॐ श्री सत्यनारायणाय नमः। हे मुनयः, ये जनाः श्रीसत्यनारायणपूजां पूर्वं कृतवन्तः तेषां कथाम् अहम् इदानीं वदामि। अवहिताः स्मः मुनिश्रेष्ठ। कदाचित् काश्यां कश्चन ब्राह्मणः वसति स्म। सः पण्डितः आसीत्, परन्तु परमदरिद्रः। प्रतिदिनं भिक्षार्थं सर्वत्र अटति स्म। एकदा भगवान् श्रीसत्यनारायणः वृद्धब्राह्मणस्य वेषं धृत्वा तस्य पुरतः समागतः। भद्रन्ते भो दीनदर्शन, किमिदं, किमर्थम् अटति भवान्? किं ब्रवीमि वर्य, दरिद्रोऽहं, मम पाण्डित्यं धनं न सम्पादयति, अतः भिक्षार्थं प्रतिदिनम् अटामि। हन्त अति कष्टमनुभवति भवान्, परन्तु कष्टविमोचनार्थं कश्चिदुपायः अस्ति। कः उपायः? कृपया सूचयतु श्रीमन्। विप्रवर्य, श्रद्धया पूज्य श्रीसत्यनारायणं दारिद्र्यात् शीघ्रमेव विमोच्यसे। वृद्धब्राह्मणः श्रीसत्यनारायणपूजाविधेः विवरणं करोति। धन्योऽस्मि धीमन्, यथोपदेशं श्रीसत्यनारायणं पूजयामि। भिक्षार्थं यत्किमपि प्राप्नोमि तेनैव पूजाविधिं साधयामि। शुभमस्तु। एतया पूजया भवान् चिरकालं सन्तोषेण जीवति। ब्राह्मणः आदिनम् उपवासं कृत्वा भिक्षार्जितेन द्रव्येण श्रीसत्यनारायणपूजां कृतवान्। तस्य भक्त्या सन्तुष्टः देवः तम् अनुगृहीतवान्। ब्राह्मणः चिरकालम् आनन्देन जीवित्वा सत्यलोकं प्राप्तवान्। ॐ श्री सत्यनारायणाय नमः। अपारा करुणा भगवतः नारायणस्य। मुनिवर, कृपया अन्याः कथाः श्राव्यन्ताम्। अस्तु। कश्चित् कुठारिकः काष्ठानि विक्रीय काश्यां जीवनं कल्पयति स्म। तस्य कथां शृण्वन्तु तावत्। काष्ठं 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 क्रीणन्तु। अहो कियत् औष्ण्यं। गृहस्यास्य पुरतः
किञ्चित् कालम् उपविशामि। अन्तः पूजा प्रवर्तते। कुठारिकः मन्त्रान् श्रुत्वा गृहजनं पृच्छति। भो ब्राह्मण, भद्रं ते, किं व्रतम् अनुष्ठीयते? एषा श्रीसत्यनारायणपूजा। अस्याः अनुष्ठानेन दारिद्र्यं मे निवारितम्। अहो भाग्यम्, अहमपि दरिद्रः। एतां पूजां कर्तुं शक्नोमि किम्? निश्चयेन कोऽपि जनः श्रीसत्यनारायणपूजां कर्तुं शक्नोति। पूजाविधानं बोधयामि। धन्योऽस्मि आर्य। अद्यतनेन सम्पादनेन पूजां निर्वर्तयामि। कुठारिकः तस्मिन् दिने धनिकानां प्रदेशे काष्ठविक्रयणं कृतवान्। द्विगुणं धनं प्राप्तवान्। तेन श्रीसत्यनारायणपूजां कृतवान्। सोऽपि चिरकालम् आनन्देन जीवित्वा सत्यलोकं प्राप्तवान्। ॐ श्री सत्यनारायणाय नमः। हे मुनयः, अहम् इदानीम् अन्यां कथामेकां श्रावयामि। वयं तु श्रोतुकामाः मुनिश्रेष्ठ। पुरा उल्कामुखनाम राजा आसीत्। सः सत्यव्रतः विष्णुभक्तः च। प्रतिदिनं मन्दिरं गत्वा ब्राह्मणेभ्यः सश्रद्धं दानं करोति स्म। तस्य पत्नी अपि सुशीला भक्ता च आसीत्। एकदा राजा उल्कामुखः पत्न्या सह भद्रशीलानदीतीरे श्रीसत्यनारायणपूजां करोति स्म। तदा साधुनामकस्य वणिजः नौका तयोः समीपे आगच्छत्। साधुः राजानं दृष्ट्वा नौकातः अवतीर्य राज्ञः समीपं सादरम् उपागतः। नमस्करोमि राजन्। भवान् भक्त्या श्रद्धया च अत्र किं करोति इति मम जिज्ञासा। हे वणिक्, अहं सन्तानहीनः। सत्पुत्रप्राप्त्यर्थं श्रीसत्यनारायणव्रतम् आचरामि। तदङ्गत्वेन एतां पूजां पत्न्या सह करोमि। नन्वेवम्, अहमपि सन्तानहीनः। अहमपि श्रीसत्यनारायणपूजां कर्तुम् इच्छामि। साधु साधु, व्रतविधानं बोधयामि। उल्कामुखः श्रीसत्यनारायणपूजाविधेः विवरणं करोति। अनुगृहीतोऽस्मि। लीलावती, अयि लीलावती। ओ शोभनमार्य, पाद्यम् अर्घ्यं च आनयामि। अद्य राजा उल्कामुखः भद्रशीलानदीतीरे सन्तानप्राप्त्यर्थं श्रीसत्यनारायणपूजां करोति स्म। तत्र तेन सह मिलितवान्। सः दयालुः। मामपि तां पूजाविधिं बोधितवान्। एवं वा? आवयोः सौभाग्यं। कदा पूजां करवाव? श्रीसत्यनारायणकृपया यदा सन्तानप्राप्तिः भवति तदा करिष्यावः। इदानीं भोजनं परिवेशयतु। केषाञ्चित् मासानाम् अनन्तरं लीलावती सुन्दरीं पुत्रीं प्रसूतवती। कलावती इति तस्याः नामधेयं तौ दम्पती कृतवन्तौ। स्वामिन्, भगवतः कृपया कलावती आगत्य आवयोः जीवनवाटिकां प्रफुल्लितवती। यथा आवां सङ्कल्पितवन्तौ तथा श्रीसत्यनारायणपूजाम् अधुना करवाव किम्? अयि, इदानीं तु सा लघ्वी बालिका। अत्र भवती तस्याः पोषणे निरता। अहमपि वाणिज्ये व्यापृतः। यदा तस्याः विवाहः भविष्यति तदा वैभवेन करिष्यावः। का हि त्वरा? गच्छता कालेन कलावती वर्धमाना सुन्दरी युवती सञ्जाता।
साधुः तस्याः उचितवरस्य अन्वेषणार्थं सर्वत्र दूतान् प्रेषितवान्। काञ्चनानगरतः सुन्दरं वरमेकं चितवान्। तेन सह पुत्र्याः विवाहं साडम्बरं कारितवान्। किन्तु तदा अपि श्री सत्यनारायणपूजा साधुना न अनुष्ठिता। पूर्वं कृतं पूजासङ्कल्पं विस्मृतवान्। अनेन कुपितः श्री सत्यनारायणः तं शप्तवान्। एकदा साधुः जामात्रा सह वाणिज्यार्थं रत्नसारनगरं गतवान्। जामातः चन्द्रकेतोः रत्नसारपुरं बृहत् अस्ति। अटित्वा श्रान्तः अस्मि। आगच्छतु, वृक्षछायायाम् उपविशाव। तदा केचन चोराः राजभवने चौर्यं कृत्वा धावन्तः साधोः अभिमुखम् आगच्छन्ति। तेषां पृष्ठतः राजभटकाः अनुधावन्ति। साधोः समीपे चौर्यवस्तूनि पातयित्वा चोराः पलायन्ते। कियद्धैर्यं! चौर्यं कृत्वा आनन्देन विश्रान्तिं कुरुतः। गच्छतां कारागारम्। अहो, अहं वणिक्। एषः मम जामाता। चोराः एतानि वस्तूनि अत्र क्षिप्त्वा तस्यां दिशि धावितवन्तः। आहाहा, का हि रेते कथा। बत, न केवलं चौर्यं करोषि, असत्यमपि भणसि। अनेन कारागारवासः नूनं वर्धते। आगच्छताम्। श्री सत्यनारायणस्य मायया कोऽपि साधोः वा जामातुः वा वचनं न शृणोति। राजा तौ कारागारं प्रेषयति। कलावती, कलावती, उत्तिष्ठ कलावती, उत्तिष्ठ। गृहे चौर्यं सञ्जातम्। पतिमहाशयौ गृहे नास्तः इति ज्ञात्वा प्रायः चोराः आगतवन्तः। अहो, किं करोमि? सर्वं नष्टम्। अहो मातः, पश्य, मम स्वर्णपेटिका अपि गता। अहो, धूर्तैः सम्पूर्णं गृहं रिक्तीकृतम्। कथं जीवेम? हा, हन्त, अधुना का गतिः? विना धनं तयोः जीवनम् अतीव कष्टकरं भवति। एकस्मिन् दिने बुभुक्षया पीडिता कलावती भोजनार्थं बहिः अटति। कियत् मम दौर्भाग्यं! राजकुमारी इव पूर्वं शाल्योदनभोजनं करोमि स्म। इदानीं तु मुष्टिमात्रम् अन्नं प्राप्तुं प्रातः कालतः याचमाना अटामि। तदापि न प्राप्नोमि। मम पादयोः शक्तिः क्षीणा। हे भगवन्, हे दयालो, पाहि माम्। हा धिक्! गृहस्यास्य पुरतः उपविशामि। तदा तस्मिन् गृहे श्री सत्यनारायणपूजा विधीयते स्म। बहिः उपविश्य सा कलावती पूजाप्रवर्तनं शृणोति। पूजानन्तरं गृहस्वामिनी बहिः आगच्छति। पुत्री, का भवती अतिश्रान्ता लक्ष्यसे? अम्बा, नाम्ना कलावती अस्मि। भोजनार्थं चिरकालम् अटन्ती श्रान्ता च दीना चास्मि। अनन्यगत्या अत्र उपविष्टा। सद्य एव अपसरामि। अयि पुत्री, तिष्ठ तिष्ठ। अद्य वयं श्री सत्यनारायणं पूजितवन्तः। पूजाप्रसादं स्वीकरोतु। अहो, मम भाग्यमेतत्। बुभुक्षानिवारणाय स्वयं भगवान् मार्गं कल्पयति। कृपया मम मात्रे अपि प्रसादं ददातु। अवश्यं पुत्री, स्वीकरोतु। कलावती प्रसादं स्वीकृत्य स्वगृहं गच्छति। कलावती, कुत्र गतवती? सायंकालः सञ्जातः। भवती गृहं न प्रत्यागता इति चिन्ताक्रान्ता आसम्। चिन्ता मास्तु मातः। कुत्रचित् श्री सत्यनारायण पूजा आसीत्। पूजा समाप्तिपर्यन्तं स्थितवती। अम्बा,
भवती अपि तदिदं श्रीसत्यनारायणपूजाप्रसादं स्वीकरोतु। भवती अपि बुभुक्षिता अस्ति किल? अहो, इदानीं स्मरामि। भवत्याः जननात् पूर्वं तव पिता अहं च श्रीसत्यनारायणपूजां करवावहै इति सङ्कल्पितवन्तौ, किन्तु न कृतवन्तौ। प्रायः तदेव अस्माकं पतनस्य कारणं स्यात्। गृहाण प्रथमम् अहं पूजाविधिं ज्ञातवती। वयमपि पूजां करिष्यामः। लीलावती पुत्र्या सह बन्धुमित्रैः सह च पूजां करोति। तया सन्तुष्टः श्रीसत्यनारायणः चन्द्रकेतुमहाराजस्य स्वप्ने प्रादुर्भूय साधुं तस्य जामातरं च कारागारात् विमोचयितुम् आज्ञापयति। भो वणिक्, क्षमस्व ममापराधम्। अहं निर्दोषौ त्वां तव जामातरं च कारागारे निबद्धवान्। ह्यः श्रीसत्यनारायणः मम स्वप्ने मया कृतं दोषं सूचितवान्। भवतः धनं वस्त्राणि च प्रतिदास्यामि। मम उपायनानि च सर्वं स्वीकृत्य जामात्रा सह सन्तोषेण स्वनगरं गच्छतु। साधुः तस्य जामाता च आनन्देन स्वगृहं प्रति प्रस्थितौ। ॐ श्री सत्यनारायणाय नमः। हे मुनयः, साधोः कथा इतोपि अस्ति, अग्रे अनुवर्तयामि। अस्तु मुनिश्रेष्ठ। साधुः महाराजात् धनं वस्त्राणि उपायनानि च प्राप्य सन्तुष्टः। जामातुः साहाय्येन सः प्राप्तं सर्वं नौकासु स्थापितवान्। श्रीसत्यनारायणः तस्य परीक्षां कर्तुं निश्चयं कृतवान्। अतः मुनिरूपं धृत्वा नदीतीरम् आगतवान्। वत्स, आवाम् अत्यपेक्षं धनं सम्पादितवन्तो। शर्करा यथा पिपीलिकाः आकर्षति तथा धनं चोरान् स्वयम् आह्वयति। अतः सावधानो भव। आमाम्, अत्र पश्य, कश्चित् मुनिः आगच्छति। असौ मुनिवेशं धृतवान् कश्चित् चोरः स्यात्। तेनाहं सम्भाष्ये। भवान् तु तूष्णीं तिष्ठतु। आयुष्मन्, भद्रमस्तु। अपि सर्वं निरामयं? किमस्ति नौकायाम्? भो ब्राह्मण, किमर्थं पृच्छति? मम वस्तूनि अपहर्तुम् इच्छति किम्? नौकायां बहुमूल्यानि वस्तूनि न सन्ति। केवलं लतापत्रादिकमेव विद्यते। अन्यत्र गच्छतु। लतापत्रादिकमेव वा? तथास्तु। मुनिः किञ्चित् दूरं गत्वा ध्याने मग्नः भवति। साधुः नौकां प्रविशति। तत्र लताः पत्राणि च दृष्ट्वा मूर्छितः भवति। अहो, किमेतत्? पुनः दौर्भाग्यं? श्वशुर, हे श्वशुर, उत्तिष्ठ। साधुं प्रबोधयितुं जलेन सिञ्चति। साधुः उत्थितः। सः महान् मुनिः स्यात्। तं चोरं मत्वा असत्यम् उक्तवान्। मुनेः तपसः प्रभावेण अधुना सर्वं नष्टं जातम्। सः दूरं न गतः स्यात्। पश्यतु, सः तत्रैव ध्यानमग्नः वर्तते। शीघ्रं गत्वा क्षमां याचावहे। आम् आम्, आगच्छतु। उभौ मुनिं प्रति धावतः तस्य समीपं प्राप्नुतः। हे महापुरुष, मया अपराधः कृतः। कृपया आवाम् अनुगृह्णातु। साधो, अश्रुप्रवाहः मास्तु। भवान् श्रीसत्यनारायणपूजां करोमि इति सङ्कल्पं कृत्वा अपि एतावत्पर्यन्तं तां पूजां न कृतवान् एव।
तदेव तव दुःखस्य कारणम्। हे प्रभो, अधुना अवगच्छामि। देवाः अपि भवतः महिमानं पूर्णतया न ज्ञातुं शक्नुवन्ति। अहं तु पामरः, तावतीं महतीम् आशां कथं धरामि। हे कृपासागर, मां पाहि। यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्तु। रक्ष रक्ष नारायण। श्री सत्यनारायणः साधोः भक्त्या सन्तुष्टः भवति। अस्तु, तव नौकां गच्छ, सर्वमङ्गलानि भवन्तु। साधुः जामाता च पुनः नमस्कारं कृत्वा गच्छतः मुनिः अपि अदृश्यः भवति। जामातः पश्य, पुनः धनं प्राप्तवन्तौ। श्री सत्यनारायणाय नमः। उभौ गृहं प्रति नौकायानेन गच्छतः। नमस्ते अम्बा, भवत्याः पतिः जामाता च गृहं प्रति आगच्छतः। अहो भाग्यं, दिष्टया वर्धसे, चिरकालं जीवेः। कलावती, रे कलावती, श्री सत्यनारायण पूजां समापितवती किम्? भवत्याः पतिः पिता च आगच्छतः। आवां नदीतीरे तयोः स्वागतं करवाव। मातः, मधुरं वणति, शीघ्रं पूजां करोमि। सत्यनारायण पूजां कुर्वतीं कलावतीं लीलावती पृच्छति। कलावती त्वरया पूजां करोति, परन्तु पत्या सह मेलनं चिन्तयन्ती प्रसादं भोक्तुं विस्मरति। मात्रा सह वेगेन नदीतीरं प्राप्नोति। अनेन श्रीसत्यनारायणः कुपितः भवति। तस्य मायया जामातुः नौका अदृश्या भवति। कलावती खिन्ना सती रोदिति। जामातः, जामातः, क्व नु खलु भवान्? क्व वा नौका? किम् इयमपि श्री सत्यनारायणस्य परीक्षा? हे भगवन्, दयां कुरु। अहं प्रति पौर्णमी श्री सत्यनारायण पूजां करोमि। भवतः करुणा भवेत्। हे साधो, तव पुत्री पूजायाः प्रसादं न स्वीकृतवती, अतः दोषः सञ्जातः। क्षमस्व प्रभो, अहम् इदानीमेव गृहं गत्वा प्रसादं स्वीकरोमि। सा शीघ्रं गृहं गच्छति। प्रसादं भुक्त्वा नदीतीरं पुनरागच्छति। तत्र पतिं तस्य नौकां च दृष्ट्वा सन्तोषम् अनुभवति। सर्वे मिलित्वा गृहम् आगच्छन्ति। यथा साधुः सङ्कल्पितवान् ततः आरभ्य प्रतिपौर्णमी श्री सत्यनारायण पूजां कृतवान्। सः इहलोकसुखानि सर्वाणि अनुभूय मोक्षं प्राप्तवान्। ॐ श्री सत्यनारायणाय नमः। हे मुनयः, तुङ्गध्वजराजस्य कथाम् इदानीं वदामि। अवहिताः स्मः। तुङ्गध्वजराजः उदारचरितः आसीत्। तथापि कदाचित् सः श्रीसत्यनारायणपूजायाः अपमानं कृत्वा महत् कष्टम् अनुभूतवान्। एकदा सः आखेटार्थं वनं गतः। मन्त्रिन् मृगयायामेव समग्रं दिनं यापितं। साम्प्रतम् अस्य वृक्षस्य छायायाम् उपविशामि। विश्रान्तिं कृत्वा राज्यं प्रति गच्छामः। अस्तु राजन्, अत्र समीपे ग्रामवासिनः सन्ति। तैः सह मिलित्वा भवतः भोजनम् आयोजयामि। मन्त्री समीपस्थं ग्रामप्रदेशं गत्वा प्रत्यागच्छति। हे राजन्, ग्राम्याः श्रीसत्यनारायणपूजां कुर्वन्ति। भवान् अपि पूजायां भागं वहतु इति ते प्रार्थयन्ते। का एषा पूजा? अस्तु,
गत्वा पश्यामः। मन्त्रिणा सह राजा ग्रामप्रदेशं गच्छति, परन्तु तेषां ग्रामीणां पूजाविधानेन सः न प्रेरितः। अहो, अग्न्यगोपानं पूजा, अस्यां पूजायां कथं वा राज्ञः मम श्रद्धा भवेत्। अहम् अत्र स्थातुमपि न इच्छामि। हे राजन्, भवान् देवताराधनां न करोति चेदपि साधु, किन्तु कृपया श्री सत्यनारायणपूजाप्रसादं स्वीकरोतु। ह अपसर, बोधनसाहसेन किं मां बाधसे? अहं किमपि खादितुं न इच्छामि। एतं पूजाप्रसादं पक्षिणः खादेयुः। एवम् उक्त्वा तुङ्गध्वजः प्रसादं दूरे क्षिपति। मन्त्रिणा सह स्वराजभवनं गच्छति। तुङ्गध्वजस्य अनुचितं कार्यं तं ज्ञापयितुं भगवान् निश्चिनोति। अत्याहितं महाराज, अत्याहितम्। उच्यतां का वार्ता? चतुस्रुभ्यः दिग्भ्यः शत्रूणाम् आक्रमणम् अभवत्। तैः सह युद्धं कृत्वा भवतः सर्वे पुत्राः वीरमरणं प्राप्तवन्तः। अहो वत्साः, कुत्र सन्ति शत्रवः? स्वराज्यगमनात् पूर्वं तान् संहरामि। ते कोशगृहात् सर्वम् अपहृत्य पुनर्गतवन्तः। अहो, सर्वं विनष्टम्। हे भगवन्, किमर्थं मां दण्डयति? क्षम्यतां महाराज, वनवासीनां श्रीसत्यनारायणपूजायाः अपमानं कृतम्। एतस्याः दुरवस्थायाः कारणं तदेव इति मम अभिप्रायः। सत्यं सचिव, अहं गर्वेण तेषां पूजां तिरस्कृतवान्, भगवत्प्रसादमपि निराकृतवान्। अहो, घोरं पापं कृतवान्। पुनः वनं गत्वा तेषाम् अन्वेषणं करवाव, क्षमाप्रार्थनाम् अपि करवाव। आम्, आगच्छ, शीघ्रं गच्छाव। तुङ्गध्वजः वनवासिभिः सह मिलित्वा श्रीसत्यनारायणपूजां यथाविधि कृतवान्। पूजां समाप्य प्रसादं भुक्तवान्। ततः राजधानीं प्राप्य धीरसैनिकानां साहाय्येन शत्रून् पराजितवान्। धनं राज्यं च पुनः प्राप्तवान्। गच्छता कालेन तस्य बहवः पुत्राः सञ्जाताः। एवं तुङ्गध्वजः चिरकालं सन्तोषेण जीवित्वा सत्यलोकं प्राप्तवान्। ॐ श्री सत्यनारायणाय नमः। महामुनयः, एषा श्रीसत्यनारायणपूजा कलियुगे प्रत्यक्षं परिणामं ददाति। तां पूजां कृत्वा वा दृष्ट्वा वा मानवाः निरामयाः दुःखरहिताः च भवन्ति। भवान् कथाः श्रावयन् श्रीसत्यनारायणपूजायाः पूजाप्रसादस्य च महत्त्वं बोधितवान्। एतां पूजां श्रद्धया कृत्वा मानवाः सन्तोषं प्राप्नुयुः इत्यत्र नास्ति संशयः इतीशम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा
सत्यनारायण